मातर्महेशदयिते महनीयमूर्ते। त्रिशूलधारिणि सुमनोहर दिव्यदीप्ते। श्रीचक्रराजनिलये श्रीमत्सिंहासनेश्वरी। कनकाम्बरधरे कनकदुर्गे तव सुप्रभातम्। आद्यन्तरहिते अत्यन्तानुकूलगते। दुर्गे दुर्मदान्धजननिवारकव्रतविधे। रक्ताम्बरधरे देवी कृपासागरी। कनकाम्बरधरे कनकदुर्गे तव सुप्रभातम्। महारौद्रे महामनोहरस्वरूपे। सृष्टिस्थितिलयादि महाकार्यकलापे। महामूलमन्त्रार्गते भवभीतिहरे।